ॐ श्रीगुरुभ्यो नमः हरिः ॐ ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तंसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मातिनित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभुक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमहवशिष्यम् अवपश्चात्तात् अव पुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवात्थरात्ता आत् अवा सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं जायते सर्वं जगदिदं त्वत्तत्तिष्ठते सर्वं जगदिदम्

त्वं मूलाधारस्थितोतिनित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यम् त्वं ब्रह्मा तुं विष्णुत्वगुरुद्रत्वमिन्द्रत्वमग्नित्वं वायुस्त्वं सूर्यस्त्वं चन्द्रवा त्वं ब्रह्म भूर्भुवस्तु गणादिं पूर्वमुच्चार्य वर्णादे तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तवमनुस्वरूपम् विकारः को पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च तेरोपम बिन्दुरोत्तर रूपम नादसंधानं सगुं हिता संधिः शैशा गणेश विद्यां गणक ऋषिः निचरद्गायत्री छन्दः श्री महागणपतिर्देवता ओम गं नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदञ्च वरदं हस्तै बिभ्राणं मोषकध्वजम् रक्तलम्बोदरम् कर्मकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम् देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्ट्यादौ प्रकृते ए एवं ध्यायति यो नित्यं स योगी योगिनां वराः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्भोदरायै कदन्ताय विघ्ननाशिने शिवसुताय श्री वरवरदमो नमः ये, ये तदथर्वशीर्षंयोते सब्रह्म भूयाय कल्पते सर्विघ्न बाध्यते सर्वतुख मेतते सपंच महापापाश्रमुच्यते सायधीया नो दिवस पापम नाशयते प्रातरधीया नो रात्रे गापम जानो पापो अपापो भवते पापोपापोधीनोपिघ्नोवते धर्मा काम मोक्षते इदम थथर्वीर शिष्याजन पेय योग योह भवते अहस्रावर्तनाद्यव्यं काममधीते तमतमनेन साधयेत अनेन गणपते मखिज्जते सवा आदमी भवते चतुर्ध्यानमसं जपते सविद्यावान भवते विद्या कदाचनेवान्जते भवते यो राज्यजते सशोवान्वते समेधावान्वते यो मोदक सहस्रेण यजते सवांचित फलम यत्साद्यः समभिर्यजते स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वान् सूर्यवर्चस्वी भवते सूर्यग्रहे महानद्यान् प्रतिमान् सन्निधौ वा जत्वान् सिद्धमन्त्रो भवति महाविद्धा आत्रमुच्यते महारोधा आत्रमुच्यते महापापा आत्रमुच्यते महामृत्युवाया आत्रमुच्यते तसर्वविद्धवते तसर्वविद्धवते यत् एवम वेदां